सप्तमोऽध्यायः चण्डमुण्डवधः ध्यानम् ॐ ध्यायेयं रत्नपीठे शुककलपठितं शृण्वतीं श्यामलाङ्गीम् न्यस्तैकाङ्घ्रिंसरोजे शशिशकलधराम् वल्लकीम् वादयन्ती कल्हाराबद्धमाला नियमितविलसच्चोलिकाम् रक्तवस्त्रान् मातङ्गीम् शङ्खपात्राम् मधुरमधुमदान् चित्रकोद्भासि भालाम् ॐषिरुवाच आज्ञप्तास्ते ततो दैत्याश्चण्डमुण्डपुरोगमाः चतुरङ्गबलोपेता ययुरभ्युद्यतायुधाः ददृशुस्ते ततो देवीमीषद्धासाम् व्यवस्थिताम् सिंहस्योपरिशैलेन्द्रः शृङ्गे महति काञ्चने ते दृष्ट्वा ताम् समादातुमुद्यमम् चक्रुरुद्यताः आकृष्टचापासिधरास्तथान्ये तत्समीपगाः ततः कोपम् चकारोच्चैरम्बिकाता नरीन्प्रति कोपेन चास्या मषीवर्णमभूत्तदा भ्रुकुटीकुटिलात्तस्य ललाटफलकादृतम् काली करालवदना विनिष्क्रान्तासिपाशिनी विचित्रखट्वाङ्गधरा नरमाला विभूषणा द्वीपि चर्मपरिधाना शुष्क क भैरवा अतिविस्तारवदना जिह्वालनभीषणाम् निमग्ना रक्तनयना नादा वेगेनाभिपतिता महासुरान् सैन्ये तत्र सुरारीणामभक्षयत तद्बलम् पार्ष्णिग्राहाङ्कुशग्राहि योधघण्टासमन्वितान् समादायैकहस्तेन मुखेतिक्षेपवारणान् तथैव रथं सारथिना सह निक्षिप्य वक्त्रे दशनैश्चर्वयन्त्यतिभैरवम् एकं जग्राहकेशेषु ग्रीवायामथ चापरम् पादेनाक्रम्य चैवान्यमुरसान्यमपोथयत् तैर्मुक्तानि च शस्त्राणि महास्त्राणि तथा सुरैः मुखेन जग्राहरुषा दशनैर्मथितान्यपि बलिनां तद्बलं सर्वमसुराणां दुरात्मनाम् ममर्दा भक्षयच्चान्यान्यांश्चाताडयत्तदा